श्रीशिवपार्वती कवचम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी। ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ। तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनम्। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां। यो जपेत्तौ सदा भक्त्या लभते परमं सुखम्। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः। कवचस्यास्य पाठेन भवबन्धविनाशनम्। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकम्। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं। यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रहः। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं। सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी। ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ। तयोः कवचमेतत्तु भयरोगविनाशकम्। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनम्। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां। यो जपेत्तौ सदा भक्त्या लभते परमं सुखम्। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः। कवचस्यास्य पाठेन भवबन्धविनाशनम्। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकम्। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं। यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रहः। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं। सप्तवारं पठेद्यस्तु। सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी। ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ। तयोः कवचमेतत्तो भयरोगविनाशकम्। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तो जीवने दुःखनाशनम्। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां। यो जपेत्तौ सदा भक्त्या लभते परमं सुखम्। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः। कवचस्यास्य पाठेन भवबन्धविनाशनम्। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकम्। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं। यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं। सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी। ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ। तयोः कवचमेतत्तो भयरोगविनाशकम्। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तो जीवने दुःखनाशनम्। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां। यो जपेत्तौ सदा भक्त्या लभते परमं सुखम्। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः। कवचस्यास्य पाठेन भवबन्धविनाशनम्। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकम्। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं। यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये। शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी। ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ। तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां। यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः। कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं। यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्या दृगनुग्रहः। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी। ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ। तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां। यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः। कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं। यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्या दृगनुग्रहः। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो। न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद् ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ, तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्, एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रहः, तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः, स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद् ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ, तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्, एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रहः, तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः, स स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेच्छ्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद् ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ, तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्, एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह, तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेच्छ्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद् ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ, तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्, एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह, तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वतीकवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वतीकवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वतीकवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वतीकवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह तयोः कृपामयं तत्त्वं। कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह, तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह, तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद् ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद् ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ तयोः कवचमेतत्तु भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तु जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम् एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ, तयोः कवचमेतत्तो भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तो जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह, तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीम्। शिवः शान्तिप्रदः साक्षात् पार्वती करुणामयी, ययोः स्मरणमात्रेण नश्यन्ते सर्वसङ्कटाः। नमः शम्भो महादेव, नमः पार्वत्यै नमः। यत्र तौ वसतः नित्यं तत्र सिद्धिर्भवेद्ध्रुवा। कृपया अवलोकयन्तौ यौ भक्तवृन्दार्तिनाशकौ, तयोः कवचमेतत्तो भयरोगविनाशकं। गौरीशं हृदि ध्यात्वा गौरीं च शशिधारिणीं पठेत् कवचमेतत्तो जीवने दुःखनाशनं। वृषारूढं शिवं वन्दे सिंहवाहं जगद्धितां, यो जपेत्तौ सदा भक्त्या लभते परमं सुखं। शिवपार्वत्याः प्रभावो दुष्करं कार्यसाधकः, कवचस्यास्य पाठेन भवबन्धविनाशनं। दुःस्वप्ननाशकं पुण्यं पापघ्नं भक्तवत्सलम्। एतत् कवचमत्यन्तं शिवदं मोक्षदायकं। गुरुशिष्यपरं तत्त्वं शिवपार्वत्यसंयुतं, यस्य स्मृत्या विमुक्तिः स्यात् तं वन्दे जगदम्बिकां। शिववाक्यं सुधावृष्टिः पार्वत्यादृगनुग्रह। तयोः कृपामयं तत्त्वं कवचत्वेन वर्तते। शिवपार्वती कवचं यो जपेत् श्रद्धया नरः स सर्वारिष्टमुक्तो भो न स शोकं पुनः व्रजेत्। इति देवी महाकाव्ये शिवपार्वती कवचं शुभं सप्तवारं पठेद्यस्तु सिद्धिं प्राप्नोति दैविकीं। श्रीदेवी महाकाव्ये शिवपार्वती कवचं शिवपार्वत्यार्पणमस्तु।